अस्तु, आरम्भे दिने अहमेव करोमि। ॐ या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती शेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्याञ्जगद्व्यापिनी वीणापुस्तकधारिणीमभयदाम् जाड्यान्धकारापहा। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां विद्याप्रदां शारदाम्। यतो हि भवन्तः जानन्ति उत्तरप्रदेश संस्कृत संस्थानम् अस्य संस्थानस्य एका गीतिका अपि अस्ति। अतः वयं वन्दनायाः परं संस्थानगीतिकां कुर्मः। संस्थानगीतिकां करिष्यति गीता महोदया। आम महोदय, नमो नमः सर्वेभ्यः, सुप्रभातम्। संस्थान गीतिका। श्रुतिसार भार विचार हारं ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेश जमकुटम् वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरम् भवभूति पंचमवेद भारत भाव पावन चंदिरम् कवि कालिदास कला दर्शयत् कवि संश्रितम् संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमकुटम् प्राकृत कवित्व विकासकं मृदुपालिकाव्य विभावकम् पुरुषार्थ पथ संसर्जकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनमलौकिकं बुधभावितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेश जमद्भुतम् योग प्रयोग पुरोहितादिसृराष्ट्रवैभव रक्षकम् निद्रानिमीलित चक्षुषां द्रुतमेव नेत्र विमोचकम् साहित्य दर्शन मूल भित्ति नवीन कवि गुण शोधकम् संस्थानमेतज्जयतु उत्तर प्रदेश जमद्भुतम्। अस्तु, पुनरेकवारं भवतां समेषामपि उत्तरप्रदेशसंस्कृतसंस्थानस्य द्वितीयस्तरीयसंस्कृतभाषाशिक्षणस्य सद्यस्ककक्षायां हार्दं स्वागतमस्ति। अद्यतनं पञ्चाङ्गम्।
पंचसहस्र-एकशतसप्तविंशतितमः युगाब्दः सूर्योत्तरायणं ग्रीष्मर्तुः आषाढ़मासः शुक्लपक्षः दशमी तिथिः शनिवासरः आङ्ग्लतिथेरनुसारं जुलै मासस्य पञ्चमतमः दिनाङ्कः 2025तमवर्षस्य। भवतां समेषां कृते मङ्गलं भूयात्। तर्हि अद्य प्रथमः दिवसः अस्ति। केचन नवीनाः सन्ति। अहं चिन्तयामि एकवारं सर्वैः साकं किञ्चित् अस्माकं परिचयः भवेत्। परिचयात् परं वयं पुनः अत्र आगमिष्यामः। पञ्चनिमेष परिचय, यतो हि प्रथमः दिवसः अस्ति अद्य, अतः परिचयं स्वीकृत्य वयम् अग्रे चलिष्यामः। तर्हि सर्वप्रथमं तु अहमेव स्वस्य परिचयं ददामि। यथा यदि शक्यते चेत् आवश्यकं नास्ति, यदि शक्यते चेत् भवन्तः स्वस्य वीडियो उद्घाटयितुं शक्नुवन्ति, वदन्ति चेत् तेन सम्यक् भवति। अस्तु, मम नाम गोपालः। अहम् उत्तरप्रदेशसंस्कृतसंस्थानस्य प्रशिक्षकः अस्मि। प्रयागराजे निवसामि। नाम भवन्तः नाम कां धाम, भवतां नाम किम् अस्ति, काम अर्थात् कार्यं किं कुर्वन्ति, पठनं कुर्वन्ति, अन्तिमा शिक्षा या अस्ति तत्, अनन्तरं धाम इत्युक्ते यत्र वसन्ति। वाक्यत्रयं वक्तव्यं। तर्हि गीता महोदय आरम्भं करिष्यति। आम् महोदय। मम नाम गीता प्रदीपराज। अहं गुजरात प्रदेशस्य अहमदाबाद नगरे निवसामि। अहं गृहिणी अस्मि। सम्यक्। पार्वती महोदय। आनंद कुमारी कैप्टन महोदय। जी महोदय। मम नाम आनंद कुमारी। अहम गुजरात राज्ये करमसद नगरे निवसामि। अहम फार्मसी महाविद्यालये सह प्राध्यापिका अस्मि। अस्तु। सम्यक्। ब्यूटी सिंह महोदय। तरुणा रानी महोदय। किमस्ति परिचयः प्रायः सर्वैः साकम् अस्ति, तथापि एकवारम् आरम्भे परिचयः भवति चेत् वरम्। इंदिरा कृष्ण। नमः। मम नाम तरुणा। अहं हरियाणा राज्यस्य रोहतक जनपदात् अस्मि। अहं विद्यार्थी एव अस्मि। विद्यार्थिनी न छात्रा। अस्तु। इंदिरा कृष्ण कुमार महोदय। नमस्ते। मम नाम इंदिरा कृष्णकुमार। अहं केरळराज्ये मलप्पुरम जिल्लायां वसामि। सर्वकारत विरमिता अस्मि। शोभनम्, उत्तमम्। पुनीत कुमार महोदय। नमो नमः। मम नाम पुनीत कुमार अस्ति। अहं छात्रः अस्मि। अहं बिहार राज्यस्य कटिहार जनपदे निवसामि। अस्तु। अनीता पांडे महोदय। इयं महोदया तु प्रशिक्षिका अपि अस्ति। आं महोदय, नमो नमः। मम नाम अनीता। अहं गृहिणी अस्मि। अहं बलिया जनपदे निवसामि। सम्यक्, शोभनं। संजना महोदय। आं महोदय, मम नाम संजना कुमारी अस्मि। अहम् अस्ति मम नाम अस्ति, तदर्थमेव परिचयः भवति। यत् दोषाः सन्ति तेषां दोषाणां परिहारः आवश्यकः। तर्हि मम नाम यत्किमपि अस्ति, अहम् अस्ति चेत् अहम् अस्मि, मम नाम अस्ति। चलतु, अन्यः कश्चित् परिचयं वक्तुम् इच्छति अथवा अग्रे चलामि? स्वयमेव इच्छति? हाँ। जी, मम नाम सुधा सिंह। अहं बिहार राज्ये मधुबनी जनपदे निवसामि। अहं संस्कृत विश्वविद्यालय दरभंगा शिक्षाशास्त्र करोमि। अस्तु, सम्यक्, समीचीनं। तत्र सर्वेपि प्रायः प्राध्यापकाः परिचिताः सन्ति। सखी इति नाम्ना कश्चित् अस्ति? हाँ महोदय, मम नाम सुखीदासः।
अहं पश्चिमबङ्गराज्ये निवसामि। अहम् अधुना शिक्षार्थी अस्मि। अस्तु, छात्र अस्मि चेत् वरं न सर्वेपि तेन सरलरूपेण अवगन्तुं शक्नुवन्ति। धोन्दिबा सरोडे महोदय। महोदय, अहं कर्णाटकराज्ये इल्कल् नगरे वसामि। अहं तन्तुवाय अस्मि। किम् अस्ति महोदय? धन्यवादः। तन्तुवाय तन्तुवाय, अस्तु शाटिका। अस्तु, आं ज्ञातवान्, सम्यक्। जयन्तकुमार महोदय, कृपया एकवारं स्वपरिचयं। सुप्रभातं महोदय। अहं कर्णाटकराज्ये बेङ्गलूरुनगरे समीपे धन्वन्तरि टेम्पल् अर्चकस्य तत्रैव अर्चकः अस्ति। अस्तु, सम्यक्, शोभनं। सुमन्तराणे महोदय। सुमन्तराणे महोदय, अन्यः कश्चित् वक्तुम् इच्छति चेत्, अन्यथा अग्रे चलामि। चलन्तु तर्हि अग्रे चलामि अहम्। अद्य वयम् आरम्भे पठिष्यामः प्रथमः दिवसः। अतः यत्र कुत्रापि यत् पठामः सर्वत्र भवति वर्णमाला विषये ज्ञानं। नाम परिचयः कथं भवति वर्णमालातः। तर्हि अद्य वयं वर्णमालामेव पठिष्यामः। किन्तु प्रश्नः भवति, वर्णमाला का? यथा जनाः पुष्पाणां मालां स्वीकुर्वन्ति, तेन माला इति रूढा अभवत्। यथा तिलस्य यत् तैलं भवति स्म तदेव भवति स्म तैलं, किन्तु इदानीं किमस्ति, तिलेन निर्मितं यद् भवति तदेव तैलं, किन्तु अधुना सर्वमपि तैलं, सर्षपस्य तैलं न यत्किमपि अस्ति सर्वमपि तैलमेव उच्यते। तथैव यथा आधुनिके समये माला इत्यनेन पुष्पमाला एव पश्यति, किन्तु माला इत्युक्ते समूहः, क्रमशः एकेन एकेन सम्बद्धा या भवति, न शृङ्खला इति अपि वक्तुं शक्नुमः। तु तदेव अत्र अस्ति, वर्णमाला, वर्णशृङ्खला। यतोहि अत्र वर्णमाला विषये वार्ता चलति, न व्याकरणं पठामः, साहित्यं पठामः अथवा कामपि भाषां पठामः, सर्वप्रथमं तस्याः भाषायाः वर्णमाला ज्ञानम् आवश्यकम्। तदर्थमेव वयम् अत्र सर्वप्रथमं वर्णमाला इति वदन्तः। तर्हि प्रश्नः भवति, न वर्णाः के? नाम वर्णानाम् इतोपि विस्तरेण श्वः कदाचित् कक्षा स्यात् वर्णविषये, तत्र उल्लिखितमस्ति, तथापि एकवारम् अहम् अत्र बोधयामि। नाम यस्य कस्यापि या लघुतमा इकाई भवति सा भवति अक्षरम्। तेन आधारेण तस्याः तस्मिन् वर्णाः भवन्ति, तेषां ज्ञानं। हिन्द्यां पश्यामः अथवा संस्कृते पश्यामः चेत् वर्णस्य भेदद्वयम्, स्वराः व्यञ्जनानि च। भेदद्वयं भवति, तर्हि स्वराः के इति प्रश्नः भवति। तदा भवति स्वयं राजन्ते, स्वयं राजन्ते, यस्य उच्चारणं स्वयमेव भवति, कस्यापि सहायतया न भवति। ये वर्णाः स्वयमेव उच्चारिताः भवन्ति ते के सन्ति? ते स्वराः सन्ति वा स्वराः भवन्ति। कथनस्य आशयः, राजन्ते किमर्थम् अत्र दत्तं? यथा राजा भवति, शासनं करोति, नियमानुसारं तु यत्किमपि करोति एव, किन्तु तस्य शासनं, तस्य वचनमेव भवति शासनं। यद् वदति सर्वे अङ्गीकारं कुर्वन्ति। तथैव अत्रापि अस्ति, स्वराणां मध्ये किमस्ति? यथा राजा अन्य कस्यापि सहायतां न स्वीकरोति, मन्त्रणां स्वीकरोति। मन्त्री अथवा अन्ये ये सन्ति मन्त्रणां कुर्वन्ति, नाम परामर्शं ददति ते, किन्तु आदेशम् अथवा शासनं कः करोति? राजा एव। तथैव अत्रापि अस्ति, स्वरेषु अपि स्वयं राजन्ते इति स्वराः।
यः स्वयमेव येषां वर्णानाम् उच्चारणं भवति, न केनापि सह। अनन्तरं द्वितीयः भेदः अस्ति व्यञ्जनस्य, नाम व्यञ्जनं बहुवचने अत्र व्यञ्जनानि, व्यञ्जनं व्यञ्जने व्यञ्जनानि, फलं फले फलानि। स्वरः इति पुल्लिङ्गे अस्ति, वर्णः पुल्लिङ्गे अस्ति, व्यञ्जनम् इति नपुंसकलिङ्गे। एतेषां व्युत्पत्तिविषये इतोपि वयं मन्ये यदा तृतीयस्तरस्य निर्माणं भविष्यति, तृतीयस्तरस्य पाठ्यक्रमस्य, तस्मिन् वयं विस्तरेण पठिष्यामः। तद् वार्ता चलति, किन्तु प्रायः प्रशिक्षकाणां व्यस्तता अथवा अन्या कापि संस्थानस्य, तस्मात् तस्य निर्माणं न जातं। बहुकालात् प्रयत्नः चलति। यदा निर्माणं भविष्यति तदा भवन्तः पठिष्यन्ति। व्यञ्जनानि कानि? अत्र यथा व्युत्पत्ति अस्ति, व्यञ्जन्ते एभिरिति व्यञ्जना, एभिः व्यञ्ज्यन्ते, नाम एतेषां केषां स्वराणां सहायतया येषां तानि भवन्ति व्यञ्जना। तो स्वर एभिः काभिः स्वरैः, स्वराणां सहायतया येषां वर्णानाम् उच्चारणं भवति, ते वर्णाः व्यञ्जनानि इति उच्यन्ते। तत्र अधुना लौकिकसंस्कृतसाहित्यानुगुणं पठामः। अनन्तरं पाणिनीयशिक्षानुसारं तथा च सामान्यव्याकरणानुसारं कति वर्णाः भवन्ति एतेषां विषये वयं पठिष्यामः। इदानीं सामान्यसंस्कृतव्याकरणे कति वर्णाः भवन्ति तद् वयं पश्यन्तः स्मः। सामान्यसंस्कृतव्याकरणे भवति 13 स्वराः भवन्ति। यथा अ, आ, इ, ई, उ, रि, ह्री, ह्री, ए, ऐ, ओ, औ। एते 13 स्वराः सन्ति। एतेषामपि भेदः अस्ति, नाम भेदोपभेदः। पूर्वं वर्णाः कति भवन्ति? वदन्तु भवन्तः, कति वर्णाः भवन्ति? कश्चित् वदिष्यति अथवा नाम स्वीकरोमि अहम्? चतुष्षष्टिः। कति वर्णाः भवन्ति? वर्णानां 360 अथवा 64। चलतु, क्षम्यतां, मम प्रश्नः असमीचीनः आसीत्, यतोहि यदहम् इच्छामि तन्न आसीत् न। वर्णस्य कति भेदाः भवन्ति? द्वे। तत्र द्वौ भेदौ भवतः अथवा भेदद्वयं भवति। अन्ते यदि संख्यां योजयामः चेत् नपुंसकलिङ्गे भेदद्वयं, भेदत्रयं, भेदचतुष्टयम् एवं। तर्हि यदि काठिन्यं भवति चेत् अन्ते संख्यां योजयन्तु, भेदद्वयं भवति। वर्णस्य भेदद्वयम्, अथवा द्वौ भेदौ भवतः द्विवचने। वर्णस्य भेदद्वयं भवति। के के स्वराः व्यञ्जनानि सर्वेषां स्मरणे स्यात्। कति स्वराः भवन्ति? 13 स्वराः। 13 स्वराः भवन्ति। तर्हि इदानीं ज्योत्स्ना महोदया, भवती एकवारम् उच्चारयतु। अ, आ, इ, उ, रि, ए, ऐ, ओ, औ। समीचीनम्, उत्तमः प्रयासः। किन्तु अ आ एवं बहु आवश्यकता नास्ति यत् शीघ्रतया अथवा अकस्मात् वक्तव्यम् एवं नास्ति न। सामान्यतया अ, आ, इ, उ, रि, ह्री। अत्र दीर्घत्वम् अस्ति। कथम् एतेषाम् उच्चारणं भवति
यदा वयम् एतेषां ह्रस्वदीर्घप्लुतविषये आगच्छामः तदा द्रक्ष्यामः। तर्हि वर्णस्य भेदद्वयं स्वराः व्यञ्जनानि। त्रयोदशस्वराः भवन्ति, व्यञ्जनानि भवन्ति त्रयस्त्रिंशत्। कति व्यञ्जनानि भवन्ति? भवन्तः यदि परस्परं वदिष्यन्ति तेन अधिकः भवतामपि लाभः भवति, ममापि पाठने सौविध्यं भविष्यति। इदानीं स्वराणां विषये पश्यामश्चेत् आरम्भे भेदत्रयं भवति, किन्तु लौकिकसंस्कृतसाहित्ये पश्यामश्चेत् लौकिकसंस्कृतसाहित्यस्य वार्ताम् इदानीं चलति, यतोहि तत्रैव त्रयोदश स्वराः भवन्ति। तत्र भेदद्वयं ह्रस्वाः दीर्घाः नाम ह्रस्वस्वराः दीर्घस्वराः। व्यञ्जनेषु पश्यामश्चेत् वर्गीयानि व्यञ्जनानि तथा च अवर्गीयानि व्यञ्जनानि। वर्गीयानि व्यञ्जनानि 25 पञ्चवर्गाः भवन्ति, तस्मिन् पञ्चवर्णाः भवन्ति, अतः वर्गीयानि 25। अवर्गीयानि व्यञ्जनानि 8 भवन्ति। तेषु अन्तस्थाः ऊष्माणः भेदद्वयं भवति, अन्तस्थाः 4 ऊष्माणः 4। इतोपि अग्रे वयं द्रक्ष्यामः। तर्हि सर्वप्रथमं ह्रस्वस्वराः ये सन्ति, क्षम्यतां स्वराः त्रयोदश सन्ति, ते के इति वयं पश्यामः। तर्हि तस्मिन् ह्रस्वस्वराः 5 भवन्ति, दीर्घस्वराः 8 भवन्ति। तर्हि ह्रस्वस्वराः के कति भवन्ति? 5। तर्हि ते के सन्ति? अ, उ, रि, लृ। एते 5 ह्रस्वस्वराः भवन्ति। अनन्तरं दीर्घस्वरेषु आगच्छामः। तर्हि आ, इ, इ, ऋकारस्य दीर्घत्वं न भवति। ए, ऐ, ओ, औ। आहत्य अत्र वयम् 8 दीर्घस्वरान् पठितवन्तः। अ, आ, इ, उ, उ, रि, रि, ऋ, ए, ओ, ऐ, औ। संस्कृतवर्णमालानुसारं हिन्द्यां तु भवति ए ऐ ओ औ, किन्तु संस्कृते पठामश्चेत् ए ओ ऐ औ इति भवति। हिंदी में ए ऐ ओ, संस्कृते ए ओ ऐ औ एवं। ए ओ ऐ औ एते 4 दीर्घस्वराः सन्ति, एतेषां ह्रस्वत्वं न भवति, यतोहि संयुक्तस्वराः सन्ति। ऋकारस्य दीर्घत्वं न भवति। मन्ये आ इ उ रि एते 4 ये सन्ति स्वराः अपि भवन्ति, ऋकारस्य दीर्घत्वं न भवति। अनन्तरम् ए ओ ऐ औ 4 संयुक्तस्वराः। एतेषां गणना यत् पश्यामश्चेत् आ इ उ रि दीर्घस्वरेषु अपि अस्ति, ए ओ ऐ औ अपि अस्ति, किन्तु ए ओ ऐ औ एते 4 संयुक्तदीर्घस्वराः इत्यपि उच्यन्ते। किं नाम अस्ति? संयुक्तदीर्घस्वराः। संयुक्तदीर्घस्वराः किमर्थं? यदा वयम् उच्चारणस्थानं पठितं तत्र वयं द्रक्ष्यामः, अतः अत्र अधिकं न वदामि। अनन्तरम् अस्ति व्यञ्जनानि। वर्गीयानि व्यञ्जनानि 25, अवर्गीयानि व्यञ्जनानि 8। पूर्वतनस्य अपेक्षया अहं किञ्चित् इदानीम् अस्मिन् सत्रे चिन्तयन् अस्मि यत् अधिकाधिकं पाठयामि, अतः व्याख्यां करिष्यामि, किन्तु भवतां किञ्चित् सहायता न्यूना भविष्यति। भवन्तः अपि वदिष्यन्ति, किन्तु पूर्वतनस्य अपेक्षया वर्गीयानि 25, कवर्गः, चवर्गः, टवर्गः, तवर्गः, पवर्गः नाम कातः मा पर्यन्तं, कादयो मावसानाः स्पर्शाः। अनन्तरम् एते 25 वर्णाः अभवन्। यथा कवर्गेषु क, ख, ग, घ, ङ बहवः पठन्ति का, खा, गा। अत्र आकारः नास्ति, अकारस्य उच्चारणं केवलं उच्चारणार्थमेव अत्र प्रयुक्तं। मूलव्यञ्जनं तु क, ख, ग, घ, ङ न च, छ, ज, झ, ञ। टवर्गे ट, ठ, ड, ढ, ण। तवर्गे पश्यामः त, थ, द, ध, न। पवर्गे पश्यामश्चेत् प, फ, ब, भ, म। आहत्य कातः मा पर्यन्तं, कादयो मावसानाः इत्यनेन सूत्रेण
का आदयः मा अवसानः मा समाप्तिः कातः मा पर्यन्तम् एते वर्णाः वर्गीयाणि व्यञ्जनानि भवन्ति अथवा स्पर्श संख्यकाः संज्ञकाः अपि भवन्ति एतेषां स्पर्शसंज्ञा अपि भवति अवर्गीयेषु पश्यामश्चेत् अवर्गीये चत्वारः अन्तस्थाः चत्वारः ऊष्माणः अन्तस्थाः के यणोऽन्तस्थाः इत्यनेन यण प्रत्याहारान्तर्गताः य व र ल एते चत्वारः वर्णाः अन्तस्थाः वर्णाः भवन्ति ततः परम् अस्ति ऊष्माणः शल ऊष्माणः च श स ह एते चत्वारः वर्णाः ऊष्मसंज्ञकाः नाम ऊष्म ऊष्म किमर्थं यतोहि ऊष्मा निस्सरति अन्तस्थाः किमर्थं नाम बहु वक्तुं प्रयत्नस्य आवश्यकता न भवति अन्तस्थः य व र ल न अन्तः एव भवति ध्वनि अथवा यदि वयं इतोपि माहेश्वरसूत्राणि पठिष्यामः तदा तत्र पठिष्यामः य व यतोहि स्वराणां स्वरेभ्यः परं य व एतेषामेव उल्लेखः अस्ति तेषाम् अर्धभाषाविज्ञानानुसारम् अर्धस्वरः इति संज्ञा भवति य व तदर्थमेव पश्यामश्चेत् तत्र ए इ ऐ ओ यु ये स्वीकुर्वन्ति किञ्चित् अत्र यथा ए तु आ एव अस्ति इ अभवत् इ आ इ अनन्तरम् ए इ ऐ इ एव अभवत् अ आ इ इ उ यु अभवत् ओ ओकारस्य तु तस्मिन् ओकारे ग्रहणं भवति तु तत्र स्वराः सन्ति किन्तु अर्धस्वराः या वा इति अनन्तरम् अस्ति चत्वारः अयोगवाहाः भवन्ति अयोगवाहाः नामके अनुस्वारः विसर्गः जिह्वामूलीयः उपध्मानः इतोपि विस्तरेण एतेषां विषये पश्यामः तत्र वर्गीयाणि 25 वर्गीयाणि 8 चत्वारः अयोगवाहाः अनुस्वारः कः भवति अनुस्वारः नाम वर्णानाम् उपरि एतस्य चिह्नं भवन्तः पश्यन्तु तत्र यत् अस्ति एवं भवति कं खं चं टं तं पम् इत्यादिकं यथा अत्र उदाहरणरूपेण पङ्कजः इति लिखितमस्ति पदं पङ्कजः अत्र अनुस्वारः अस्ति व्याकरणानुसारं पश्यामश्चेत् तत्र पञ्चमः वर्णः अत्र आगतः पङ्कजः इति शुद्धम् अभवत् किन्तु अस्ति किं तथानुगुणमेव एतेषाम् उच्चारणं भवति बहवः पृच्छन्ति किं नकारस्य उच्चारणं कुर्मः न अथवा मकारस्य कुर्मः तु वर्गेषु ये व्यञ्जनाः अन्तिमरूपेण अनुस्वारात् परं यत् व्यञ्जनमस्ति तस्य व्यञ्जनस्य अनुसारमेव उच्चारणं भवति का अस्ति अतः अङ्गावत् उच्चारणं भवति पङ्कजः एवम् अनन्तरम् आगच्छति विसर्गः विसर्गः नाम एतस्य चिह्नम् अत्र भवन्तः ककारात् परं पश्य विसर्गस्य चिह्नं यथा कः खः सः रामः मोहनः सोहनः न विसर्गः मध्येपि विसर्गः अस्ति जिह्वामूलीयः मध्येपि विसर्गः उपध्मानीयः अपि विसर्गः न रामः मध्येपि विसर्गः कृष्णः मध्येपि विसर्गः विसर्गः वर्णात् परम् अस्य उल्लेखः भवति जिह्वामूलीयः भवति कखाभ्यां पूर्वं कखाभ्यां प्राकृतविसर्गपूर्वं यत् नाम ककारात् पूर्वम् अथवा खकारात् पूर्वं यदि विसर्गः अस्ति तर्हि तस्य उच्चारणम् अर्धविसर्गवत् भवति प्रश्नः भवितुं शक्नोति महोदय कथम् अर्धविसर्गवत् उच्चारणं भवति तर्हि कथं भवति वदामि नाम यदि ककारः अस्ति विसर्गात् परं यदि ककारः अस्ति तर्हि अर्धककारं वदन्तु अथवा व्यञ्जनस्य उच्चारणं कुर्मः तस्य व्यञ्जनस्य उच्चारणं करिष्यन्ति तद् व्यञ्जनं तु स्वयमेव अर्धम् एव भवति तत्र केवलं स्वराणाम् उच्चारणार्थं स्वराणां सहायता स्वीकृता भवति तथैव अत्र खकारमध्येपि पश्यामश्चेत् खकारात् पूर्वं विसर्गः अतः अत्रापि आगमिष्यति किं खकारः तर्हि रामः करोति
तदा रामः करोति। तथैव यदि कृष्णः खादति इति वाक्य पदद्वयमस्ति, अस्य वाक्यस्य उच्चारणं कुर्मः तदा खकारात् पूर्वं विसर्गः अस्ति, तस्मात् अत्र अर्धविसर्गवत् भविष्यति। तर्हि कृष्णः खादति, कृष्णः खादति, कृष्णः खादति, कृष्णः खादति न, कृष्णः खादति। तथैव उपध्मानीयः अस्ति। उपध्मानीय मध्ये किमस्ति? यथा जिह्वामूलीयः मध्ये कक्का तथा अथवा खा भवति, तथैव उपध्मानीयेषु पा अथवा फा भवति। नाम पफाभ्यां पूर्वं प्रागर्थविसर्ग। तर्हि प्रागर्थविसर्ग उपध्मानीयः। तर्हि पकारात् पूर्वं किमस्ति? विसर्गः, अथवा मकारात् परं विसर्गः, विसर्गात् परं पकारः। अतः एव अत्र पकारात् पूर्वं विसर्गः यः अस्ति तस्य अर्धविसर्गवत् उच्चारणं भविष्यति। मूलं पदं रामः पठति, पदद्वयम्। अस्य उच्चारणं यदा कुर्मः तदा रामः पठति, रामः पठति, न अर्धपकारस्य उच्चारणम् अत्र, अथवा पकारव्यञ्जनस्य उच्चारणम् अत्र योजयामः। अग्रे अस्ति कृष्णफलं खादति। अत्र कृष्णः फलं पदद्वयम् उच्चारयामः तदा सामान्यतया कृष्णः फलं, किन्तु वाक्येषु वदामः चेत् यदि फकारात् पूर्वं विसर्गः तर्हि कृष्णफलं खादति। सर्वेपि ज्ञातवन्तः? आं महोदय। तर्हि कति स्वराः भवन्ति? आं महोदय। कति स्वराः भवन्ति? त्रयोदश स्वराः भवन्ति। त्रयोदश स्वराः भवन्ति। कति व्यञ्जनानि भवन्ति? त्रयस्त्रिंशत् व्यञ्जनानि भवन्ति। सम्यक्, समीचीनं। तर्हि 33 व्यञ्जनेषु वर्गीयाणि व्यञ्जनानि कति भवन्ति? 25। पूर्णं वाक्यं न, 25 वर्गीयाणि व्यञ्जनानि भवन्ति। कति अवर्गीयाणि व्यञ्जनानि कति भवन्ति? अत्र सम्यक्, समीचीनं। तर्हि 33 25 अष्ट कति अभवन्? 33। अयोगवाः किमस्ति? लौकिकसंस्कृतसाहित्ये अस्य योगः न विद्यते, तदर्थमेव व्यञ्जनेषु पृथक् व्यञ्जनं नास्ति। अतः पृथक् रूपेण यस्य योगः नास्ति, अयोगः न, यथा यस्य पुत्रः नास्ति अपुत्रः इति, तथैव यस्य योगः नास्ति, जिसका जोड़ नहीं, कुत्र व्यञ्जनेषु, अनन्तरं किम् उपयोगं वहति, उपयोगः भवति तस्य, अतः अयोगवाः इति संज्ञा अस्ति, नाम अस्ति न। एते व्यञ्जनेभ्यः पृथक् सन्ति चत्वारः। लौकिकसंस्कृतसाहित्ये चतुर्णाम् अपि प्रयोगः न भवति, केवलं कस्य कस्य प्रयोगः भवति तद्वयम् अग्रे द्रक्ष्यामः। इदानीं संयुक्तवर्णाः के, कथम् एतेषाम् उच्चारणं भवति? यतोहि संयुक्तवर्णानां ज्ञानं न भवति चेत् वयं तत्र वर्णमाला विषये कथम् अत्र संयोजनं, कथम् उच्चारणं करणीयं तद् न कर्तुं तद् न शक्ष्यामः। तदर्थमेव अत्र संयुक्तवर्णाः दत्ताः सन्ति। तर्हि आगच्छामः सर्वप्रथमं संयुक्तवर्णेषु प्रप्रथमं यदस्ति क। यथा कक्षा वदन्ति न, बहवः किं वदन्ति अस्य उच्चारणं कक्षा, समीचीनं न भवति। प्रायः अहं यदा पाठयामि एकस्य मित्रस्य उदाहरणं ददामि। देहल्यां सः शिक्षाशास्त्रीं कुर्वन् आसीत्, B.Ed। एकस्यां कक्षायां सः गतवान्, उक्तवान् हिन्दीं पाठयन् आसीत्, यतोहि प्रायः हिन्दीशिक्षकाः हिन्दीं संस्कृतं च पाठयन्ति अथवा तद्विषयं स्वीकुर्वन्ति। उक्तवान् इस कक्षा के छात्र खड़े हो जाएं, सर्वेपि हसनं कुर्वन्तः, हसनं कर्तुम् आरब्धवन्तः। कश्चित् पृष्टवान्, छात्रनायकम् उक्तवान् किमर्थम् एते हसन्ति? ते उक्तवन्तः महोदय अत्र कक्षा न वदति न, कक्षा। अथवा यदि भवन्तः यदि योगी महोदयस्य, उत्तरप्रदेशस्य मुख्यमन्त्री यः अस्ति तस्य भाषणं यदि श्रुतवन्तः स्युः न, तर्हि तत्र लेखः साक्षात् रूपेण
महोदयः महोदय ध्वनि सम्यक् न आयाति। अस्ति वा? हरि ओम्। अन्यः कश्चित् ध्वनि वदेत्? स्पष्टं नास्ति महोदय। कदाचित् अन्तर्जालीया समस्या भवति। एकनिमेषः कामपि व्यवस्थां करोमि। तर्हि कथनस्य आशयः अत्र संयुक्तवर्णाः ये भवन्ति एतेषाम् उच्चारणस्य ज्ञानं सम्यक् रूपेण स्यात्। इदानीं समीचीनतया गच्छति वा न गच्छति? हरि ओम्। हरि ओम्। अधुना न सम्यक् श्रूयते। सम्यक्तया न आगच्छति। एकनिमेष तर्हि भवन्तः एकनिमेष केवलं इयं यच्छन्तु, अहं व्यवस्थां करोमि। तावत् इदानीं यावत् अस्ति किञ्चित् अहं वदन् अस्मि, व्यवस्थां कुर्वन् तावत् संयुक्तवर्णाः के भवन्ति, कीदृशाः भवन्ति एतेषां विषये वयं पश्यामः। संयुक्तवर्णेषु किं भवति? यथा क्षकारस्य इति अस्ति, एतस्य उच्चारणं कीदृशं भवति, कथं भवति, वयं सर्वप्रथमं पश्यामः। तर्हि क अनन्तरं श अनन्तरम् अ, नाम क योगः श योगः अ। महोदय ध्वनि सम्यक् न आगच्छति। इदानीम् आयाति वा न? हरि ओम्। हरि ओम्। अस्तु, धन्यवादः। तर्हि सर्वप्रथमं वयं क्ष इत्यस्य उच्चारणं पश्यामः। क्ष इत्यस्य उच्चारणं भवति क योगः श योगः अ। नाम अत्र षकारः अस्ति, तर्हि मध्ये अकारस्य योगः नास्ति। तर्हि ज्ञ इति अस्ति, द्वितीयः वर्णः अस्ति ज्ञ। ज इकारः य योगः ञ योगः अ, अनेन भवति ज्ञ। त्र इत्यस्य पश्यामश्चेत् त योगः र योगः अ। ध्वनि मम स्पष्टतया गच्छति वा न? आगच्छति। आं महोदय। अस्तु। ग्रामे अस्मि सम्प्रति तु गृहस्य अन्तः न भवति, अतः बहिः आगतवान्। चलन्तु। अनन्तरं द्य अस्ति। यतोहि सरलः विषयः अस्ति, अतः अहम् अधिकं चिन्तयामि। अन्ये भवन्तः वदिष्यन्ति, किन्तु यत् अग्रिमं पदमस्ति ध, यथा युद्धं भवति न, तर्हि दकारः योगः धकारः योगः अ। तत्र किमस्ति? ऑटोमेटिक अस्ति, यतः क्या भवति? पुनः योजयामि। ब्र अस्ति न, तर्हि ब योगः र योगः अ। यः कः वदिष्यति? गीता महोदय। योगः य योगः अ। विसर्गः आ नास्ति, विसर्गः अस्ति। आं महोदय, क्षम्यताम्। अग्रे अस्ति श्र। श्र इत्यस्य वदिष्यति गिरा महोदय। इंदिरा महोदय।
साक्षी महोदया। सरलमेव अस्ति, अत्र किमर्थं बहुचिन्तनं। श योगः र योगः अ, यावत्पर्यन्तं वयम् अकारं न योजयामः तावत्पर्यन्तं पूर्णं पदं न भवति अथवा पूर्णः शब्दः न भवति। यत्र नास्ति संयुक्तवर्णेषु न भवति केवलं। यथा श योगः र मध्ये अकारः नास्ति, अन्यथा संयुक्तवर्णत्वं न आगमिष्यति, पूर्णवर्णः भविष्यति। संयुक्तवर्णेषु अर्धवर्णः भवति एव। म यथा छद्मः, तर्हि कः वदिष्यति? तरुणा महोदया। द योगः म योगः अ। सम्यक्। अग्रे रीता महोदया वदिष्यति। र र आ। योगः इत्यपि मध्ये मध्ये योजयन्तु। अस्तु। स्वाति महोदया। शब्दः एकः भवति न, तर्हि द इत्यस्य किं भविष्यति? चारुलता महाराणा महोदया। आं महोदय। द योगः ब योगः अ। तत्र ब योगः द योगः आ भविष्यति। संजना महोदया द्वे। जना कुमारी वदतु। द व ए। द योगः व योगः ए। अस्तु। आनन्दकुमारी कैप्टन महोदया उक्तवती। न महोदय। अस्तु, वदतु तर्हि। ह योगः म योगः अ। अत्र किमस्ति? अनेनैव ज्ञानं भवति। बहवः ब्रह्माजी वदन्ति, ब्रह्मा न ब्रह्मा भवति न, ब्रह्म भवति, ब्रह्म अथवा ब्रह्मा। ब्रह्माजी देवेषु गणना भवति, ब्रह्मसंज्ञा सर्वेषां देवानां भवितुं शक्नोति। ब्रह्म न, ब्रह्म सत्यं जगन्मिथ्या, सर्वेषां प्राणिनां ब्रह्मीति संज्ञा भवितुं शक्नोति। यदि ह योगः म योगः आ भवति, म योगः ह न भवति, न ब्रह्म न भवति, ब्रह्म भवति। अतः उच्चारणं सम्यक् करणीयं। महोदय इसको बोला कैसे जाएगा? ब्रह्म ब्रह्मा। नहीं, हीरा बोला जाएगा, क्या बोला जाएगा? क्या कथम? यथा एवं तु न, संयुक्तवर्णेषु केवलम् एवं म इति न भविष्यति। म एतदेव वक्तुम् इच्छामः चेत् म, किन्तु शब्देषु भवति न, संयुक्तवर्णानां प्रयोगः कस्मिंश्चित् शब्दे भवति। यथा ब्रह्मा, बाबा किं पठन्ति? या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता ब्रह्मणा ब्रह्मा, या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता। चलन्तु, प्र इत्यस्य प्रयोगः बहु अधिकः भवति। पुनीत महोदय। प योगः र योगः अ। चलन्तु, संयुक्तवर्णविषये भवन्तः पठितवन्तः। इदानीम् एतेषां वर्णविच्छेदः कथं भवति इत्यस्मिन् विषये वयं पठामः। वर्णविच्छेदः नाम अनेन एकं तु भवन्तः कथं भवति इति ज्ञातवन्तः, किन्तु तत्र वर्णविच्छेदेन किं भवति? मात्रा ज्ञानं भवति। कुत्र कथं मात्रा योजयामः तेन सम्यक् भवति। तु यथा क्षत्रियः, प्रथमम् अहं वदामि, अनन्तरं भवन्तः वदिष्यन्ति। यथा क योगः श योगः अ योगः त योगः र योगः इ योगः य योगः विसर्गः इति भवति क्षत्रियः।
यथा तस्य ध्यानं भाषणं सुरक्षा में लगे हुए, तो सुरक्षा सः वदति समीचीनतया उच्चारणं, सुरक्षा नहीं अथवा कच्छा नहीं, न क्षत्रिय नहीं, क्षत्रिय सुरक्षा इत्यादिकम्। चलन्तु ज्ञानम् इत्यस्य उच्चारणं यथा अस्माकम् उत्तरभारतीयेषु अत्र ज्ञानमेव प्रसिद्धं, किन्तु वैदिकाः ये भवन्ति अथवा दाक्षिणात्याः ये ज्ञा इत्येव वदन्ति। शुद्धम् उच्चारणं तु ज्ञा एव। प्रचलिताः यतोहि क्षेत्रीयः प्रभावः भवति उच्चारणेषु, तदर्थं अथवा वयं पठितवन्तः तस्मादपि कारणात् तदेव भवति, ज्ञानमेव वदन्ति, कथम् अस्ति ज्ञानं। तर्हि सर्वप्रथमं कः वदिष्यति ज्ञानमित्यस्य वर्णविच्छेदम्? अहं महोदय। तरुणा महोदय, अस्तु। ज योगः य योगः आ योगः न योगः अ योगः म। सम्यक्। यत् अन्तिमं व्यञ्जनं यदस्ति हलन्तयुक्तं तत्तु व्यञ्जनमेव, तस्मिन् स्वरस्य आवश्यकता नास्ति। समीचीनं। रीता सिंह महोदय, त्रिशूलं। ता योगः रा योगः इ योगः शा योगः उ योग ला योग आ योग मा। भवत्याः उच्चारणे किमस्ति? ज्ञानं नास्ति, यत् ह्रस्वत्वम् अस्ति अथवा दीर्घत्वं, नाम ह्रस्वदीर्घयोः मध्ये भेदः स्पष्टः नास्ति। अतः अस्मिन् स्पष्टता स्यात्। तो बस थोड़ा सा मुंह खोलिए, बस ता नहीं, ता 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 एवं उच्चारणं करें। ता से तरबूज की जगह ता से तारबूज हो जाएगा। ता से तारबूज। चलन्तु तर्हि अनन्तरं यत्र दीर्घत्वं यत्र ह्रस्व इकारः अस्ति तर्हि त योगः र योगः इ पठन्ति न इ उ। तर्हि तथैव अत्रापि अस्ति। बाराखडि यत्र वयं पठन्तः स्मः, अनेनैव चटकाः अपि समर्थनं कुर्वन्ति। चलन्तु विद्यालयः। महोदय पुनः वदामि? पर्याप्तं। पुनः वदिष्यति चेत् भवती एव अहं कथां न श्रावयितुम् इच्छामि, प्रथमः एव दिवसः, अन्यथा कथा स्मरणे आगच्छति मम। चलतु, सखी महोदया वदिष्यति विद्यालयः। सखीदासः। आं महोदय। व्य इक्तः इ इक्त द इक्त य इक्त आ इक्त ला इक्त आ इक्त्य य इक्त्य विसर्ग। सम्यक्। तर्हि कुत्र कस्मिंश्चित् अहं दोषयुक्तं दृष्टवान् आसम्, विस्मृतवान्। चलतु, किमपि अहं ध्यानं दत्तवान् आसम्, किन्तु यदा वक्तुम् आरब्धवान् विस्मृतं मया। ब्यूटी सिंह महोदय। बुद्धिः। बुद्धेः प्रयोगं करोतु ब्यूटी सिंह महोदय। न वदिष्यति, नाम ब्यूटी ज्ञानं प्रदर्शयितुं न इच्छति। नेहा महोदय। स्नेहा महोदया। जी। वाक्यम। फिर से बोलिए, क्या बोले थे? बुद्धि ही, बुद्धि ही बोले थे। बुद्धि ही। ब योग उ योग। हाँ, तत्र ध्यानम् आगतं। योगा न भवति, योगः। योग। हाँ, आंग्ले वदन्ति योगा। रामायण महाभारत एक बार अहं शृण्वन् आसम् अन्ताराष्ट्रियायां संगोष्ठ्यां
कश्चिदेकः जी विदेशात् आगतवान् आसीत्, सः रामायण यत्र दीर्घत्वम् अस्ति तत्र ह्रस्वत्वं कुर्वन्ति ते, यत्र दीर्घत्वं नास्ति, दीर्घः वर्णः नास्ति, तत्र ते दीर्घं कुर्वन्ति। रामायण अथवा रामायण, महाभारत, एवं जी वयं भारतीयाः, वयं वैदेशिकाः न, तर्हि योगा न, योग इति वदामः हिन्द्यां, संस्कृते भवति योगः। यथा तत्रापि अस्ति युजिर्योगे युजसमाधौ तथा च युजसंयमने धातुत्रयं भवति। तर्हि युजसमाधि धातुना भवति योगः इत्यस्य व्युत्पत्तिः। केचन अन्यस्मिन् अपि स्वीकुर्वन्ति, सः विषयः भिन्नः, किन्तु अत्र अस्ति युजिर्योगे, जोड़ के अर्थ में योग धातु का प्रयोग, अतः योगः, योगा न। ठीक, योग वदतु इदानीं। द योग दकारात् परम् अस्ति ध, जी योग योगः, योगा न, योग योगः, ई इ योगः, ई अत्र इ योगः विसर्गः, अत्र द्वयं पदम्, अत्र तु योग एकस्मिन्नेव विसर्ग दत्तमस्ति, इ योगः विसर्गः। चलतु, जी जी ब्राह्मणः, ब्राह्मणः इत्यस्य वदिष्यति कः? रवि महोदय वदिष्यति? अस्तु, अन्यः कश्चित्? चारुलता महोदय। आं महोदय ब योगः र योगः आ योगः ह योगः म योगः अ योगः ण योगः अः अहन विसर्गः। एतस्यैव ज्ञानम् अत्र अस्य करणीयमस्ति। अग्रे अस्ति ह्यः, ह्यः इत्यस्य उच्चारणं महोदय करिष्यति? आयाति। आनन्दकुमारी कैप्टन महोदय हस्तम् उत्थापितवती। ह्यः। जी महोदय। ह योगः, य योगः विसर्गः, अह। अह न, विसर्गः एव पर्याप्तम्। अह इति आम् आम्। चलन्तु, तर्हि वयम् अग्रे अत्र पश्यामः। इदानीं तः पूर्वं वयं पठितवन्तः लौकिकसंस्कृतसाहित्यविषये यत् केवलं स्वराणां भेदद्वयं भवति, किन्तु मुख्यतया संस्कृतव्याकरणे पश्यामः तदा स्वराणां भेदत्रयं, नाम त्रयः स्वराः भवन्ति। स्वरा कतिधा प्रश्नाः विविधप्रकारेण भवितुं शक्यन्ते, कतिधा अथवा कति प्रकारकाः, एवं तथैव तु स्वराणां भेदत्रयं भवति, त्रयः स्वराः भवन्ति, त्रिविधाः स्वराः भवन्ति। त्रिविधाः कीदृशाः? यथा ह्रस्वस्वराः, दीर्घस्वराः, प्लुतस्वराः। प्रश्नः भवति, ह्रस्वस्वराणाम् उच्चारणं कथं भवति, कथं ज्ञानं भविष्यति यत् एते ह्रस्वस्वराः सन्ति? तदर्थमेव अत्र प्रथमं श्लोकः अस्ति। अत्र किमस्ति? ह्रस्वस्वराः के? पञ्चह्रस्वस्वराः भवन्ति, अ दि दृ। तर्हि एकमात्राकालिकः यः स्वरः भवति सः ह्रस्वस्वरः भवति। कथम्? एकबारं निमेषं, भवन्तः निमेषं पलक एक बार जब झपकाएंगे तो जो काल होता है सह कालः सह समयः ह्रस्वस्वराणां भवति। एवं नास्ति हम तो झपकाएंगे ही नहीं, रहेंगे, तो तावदपि न करणीयं। सामान्यतया सामान्याया परिस्थिति तस्यां परिस्थित्यामेव न, सामान्यतया यद् भवति सः कालः ह्रस्वस्वराणां भवति, सामान्यतया यदा कुर्वन्ति। एकमात्राकालिकः स्वरः यः भवति ह्रस्वस्वराणां भवति। कथनस्याशयः ह्रस्वस्वराणाम् उच्चारणार्थम् एकमात्राकालः आवश्यकः भवति। उदाहरणं
इ उ इ ऋ अभवत्। केवलम् एकमात्रा एव अत्र अस्ति। अग्रे अस्ति दीर्घस्वराः। भवन्तः उच्चारणं स्वयमेव म्यूट् वा भवितुम् इदानीं कर्तुं शक्नुवन्ति अथवा अनन्तरं कर्तुं शक्नुवन्ति, यथा भवताम् इच्छा। दीर्घस्वराणां पश्यामश्चेत् आ इत्युक्ते द्विमात्राकालिकः स्वरः दीर्घस्वरः भवति। द्विमात्राकालिकः इत्युक्ते 2 बार पलक झपकाने का जितना समय होता है सह एव समयः दीर्घस्वराणां भवति। तर्हि 2 बार अभवत्। अथवा अङ्गुल्या अत्र कर्तुं शक्नुवन्ति। आ इ ई ए ऐ उ औ द्विमात्राकालः अत्र अभवत्। द्विमात्राकालः का समय महोदय ध्वनि सम्यक् न आयाति। इदानीं सम्यक् अस्ति।
ततः परम शांति मंत्र मंत्र विरमामि। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियं प्रियं च नानृतं ब्रूयात् एष धर्मः सनातनः। अस्य अर्थम् एकवारम् अहं बोधयामि, तदनन्तरम् उच्चारणं भवन्तः करिष्यन्ति। सत्यं ब्रूयात्, सत्यं वक्तव्यं, सत्यं वदनीयं, प्रियं ब्रूयात्, सत्यं वदनीयं, प्रियं वदनीयं। नाम असत्यम् असम्यक् सत्यं यदस्ति न ब्रूयात् सत्यमप्रियं। तर्हि प्रसन्नाः भवन्ति, सत्यं ब्रूयात्, सत्य बोलना चाहिए, प्रियं ब्रूयात्, प्रिय बोलना चाहिए, न ब्रूयात् सत्यमप्रियं। सत्यम तो अस्ति किंतु अप्रियम अस्ति। सत्य बात है लेकिन किसी को लगने वाली है, अप्रिय है, सा वार्ता अपि न वक्तव्या, तत् वाक्यमपि न वक्तव्यम। प्रियम च नानृतं ब्रूयात्। अच्छा चलेगा, ठीक है, बहुत इनको अच्छा तो लगेगा, किंतु मिथ्या भाषणं करोति। प्रियम च, प्रियम अस्ति किंतु अनृतम अस्ति, क्या अस्ति, अतः अनृतम अपि न ब्रूयात्। प्रियम अनृतम यदस्ति न, यथा चाटुकाराः ये जनाः सन्ति, प्रियम अस्ति किन्तु असम्यक् अस्ति, मिथ्या भाषणं कुर्वन्ति, किं वदन्ति, नीम के पेड़ पे चढ़ाना किमपि भवति, तदपि न करणीयम्। एषः धर्मः सनातनः, अस्माकम् एषः धर्मः एव सनातनः धर्मः अस्ति। एतदेव अधः लिखितमस्ति। तर्हि कश्चिदेकः अथवा द्वयम् उच्चारणं कुर्यात्, अनन्तरं वयं विरमामः। कः करिष्यति उच्चारणम्? सन्ति, एकवारम् अहं पश्यामि। इन्दिरा महोदय अस्ति? आं महोदय। एकवारं भवती उच्चारणं करोतु। आं महोदय। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियं प्रियं च नानृतं ब्रूयात् एष धर्मः सनातनः। सुमन्त महोदय। आं महोदय। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियं प्रियं च नानृतं ब्रूयात् एष धर्मः सनातनः। अत्र आकारः अस्ति। सत्यं ब्रूयात् प्रियं ब्रूयात् ब्रूयात् सत्यमप्रियं प्रियं च नानृतं ब्रूयात् एष धर्मः सनातनः। Yes. सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियं प्रियं च नानृतं ब्रूयात् एष धर्मः सनातनः। सम्यक् समीचीनं। इतोपि किञ्चिदेव परिवर्तनं करणीयं। परिवर्तनं नाम किम्? अनुष्टुप् छन्दसि अष्टवर्णाः भवन्ति प्रतिचरणम्। तरी 8 वर्णों के बाद थोड़ा सा सांस ले लेना है, स्टॉप कर लेना है, रुक जाना है। सत्यम ब्रूयात् प्रियं ब्रूयात्, रुक गए। अब ब्रूयात् सत्यमप्रियं प्रियं च नानृतं ब्रूयात्
एष धर्मः सनातनः न पर्याप्तम् अस्तु भवन्तः अन्येपि अस्य अभ्यासं कुर्वन्तु अद्य शान्तिमन्त्रं प्रतिदिनं भिन्नभिन्नजनाः भिन्नकार्यं करिष्यन्ति इदानीम् अद्य पार्वती महोदया शान्तिमन्त्रं विरामं करिष्यति पार्वती महोदया सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् ॐ शान्ति शान्ति शान्तिः अत्र किमस्ति अत्र पाठभेदः अस्ति मा कश्चित् दुःखभाग् भवेत् एकः पाठः इतोपि भवति तर्हि तदपि समीचीनम् एतदपि समीचीनं सर्वे भवन्तु अत्र एकवारं बोधयामि येन अग्रे त्रुटिं न कुर्युः सर्वे भवन्तु सुखिनः सर्वे सुखिनः भवन्तु सभी सुखी हों सर्वे सन्तु निरामयाः सर्वे निरामयाः सन्तु सभी निरोगी हों बहवः पठन्ति सर्वे सन्तु निरामयाः सन्तु न सन्तु सर्वे भद्राणि पश्यन्तु सभी कल्याणकारी देखें नाम बातों को करें देखें चाहिए माँ कश्चित् दुःखम् आपनुयात् कश्चिदपि दुःखं मा आपनुयात् कोई भी दुःख को न प्राप्त करे अथवा माँ कश्चित् दुःख भाग भवेत् कोई भी दुःख का भागी अस्तु सर्वेभ्यो धन्यवादः पुनर्मिलामः श्वः समयेन आगच्छामः अन्यस्य चेत् भवन्तः प्रष्टुं शक्नुवन्ति न महोदय अस्तु तर्हि श्वः आगच्छामः 10 मिनिट्मेव जातं भवति 10 मिनिट् पहले पाठ्यक्रमस्य सिलेबसः ग्रुप् मध्ये ददातु पाठ्यक्रमस्य तत्र सिलेबस् न यत् पाठयामि तत् सर्वं लिखिष्यति अस्तु यावत् पाठयामि तावत् भवतां पार्श्वे मिलिष्यति तत्र किं किं विषयाः सन्ति तद्विषये किञ्चित् ग्रुप् मध्ये हाँ तो यत् पाठयामि तत् सर्वमपि ते विषयाः तत्र आगमिष्यन्ति अस्तु धन्यवादः धन्यवादः महोदय नमो नमः नमो नमः पुनः मिलामः